शयानभूता सूक्तैर्यमेव निगमः कथितैः सुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसः प्रतिभाविताभिः ताभिर्ययैव निजरूपतया कलाभिः गोलोक एव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि जनच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिकलानि यमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णस्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभाप्रभवतो जगदण्डकोटिः कोटिश्वसेषु वसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि मायावि यस्य जगदण्डशतानि सूते त्रैगुण्यवेदवितायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसत्मतयः मनसो यः प्राणिनां प्रतिफलेन भुवनानि जयत्यजस्रम् गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि जदाम्नि तले च तस्य गोविन्दमादिपुरुषं तमहं भजामि विकारविशेषयोगा सञ्जायते नैततः पृथगस्ति एकः यशम्भुतम् अपि ततः शिवातिरेव हि रसान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यत्कारणार्णवजलेन लक्ष्मयोगा निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमथावलम्ब्य जीवन्ति लोमविलजः जगदण्डनाथः विष्णुर्महाशैलयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि आस्वायथास्मसकलेषु नितेषु तेजः स्वीयं कियत्प्रब्रह्माययेष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं यत्पादपल्लवयुगं विनिधाय कुम्भा द्वन्द्वे प्रणामसमये च गणाधिराजः विघ्नान्विहन्तुम् धर्मोऽतपापनिषयस्तुदयस्तपांसि ब्रह्मादिकीटिपटवादयश्च जीवः यच्चमान्तविभवप्रकटप्रभावः यस्मिन्दरोपमसवेन्द्रमहोत्सकर्मा वन्दानुरूपफलभाजनमातनोति कर्माणि निर्दारि किन्तु च भक्तिभाजा यन्त्रोदकामसहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिन्त्य तस्य सदृशिं तनुनापुरेते श्रियङ्गानिमेषाधाय